निशीथे तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यं दिशीन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं कलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं महार्हवैदूर्यकिरीटकुण्डल द्विषापरिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत सविस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमो स्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ तवधार्य पूरुषं परं नताङ्गः कृतधिः कृताञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गतभिः प्रभाववेत् श्रीवसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वार्गे त्रिगुणात्मकं तदनुत्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे यथेमे विकृता भावास्तथा ते विकृतैः सह नानावीर्यास्पृथग्भूतविराजं जनयन्ति सन्निपत्य समुत्पाद्य दृश्यन्ते नुगता इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैर्ग्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वाद् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निधि व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यग्यतस्त्यक्तमुपाददत् पुमान् त्वतोऽस्य जन्मस्थितिः संयमान् विभो वदन्त्यनीहादगुणादविक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसो गभृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुर्गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूथपैर्निर्व्यूह्यमानानि हनिष्यसे चमू अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वाग्रजांसेऽन्यवधीः सुरेश्वर सतेवतारं पुरुषैः समर्पितं श्रुत्वा गुणैवाभिसरत्युदायुध श्रीशुक उवाच अथैनम् आत्मजं वीक्ष्य महापुरुषलक्षणं देवकीदम् उपाधावत् कंसात् भीता सुविस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तमात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयांस् तं
त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पदाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति सत्वं घोरादुग्रसेनात्मजानस् त्राहित्रस्तान् भृत्य विप्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां कृषीष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्धेतो कंसादहमधीरधीः उपसंहार विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापद्मश्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भको भूद् अहो नृलोकस्य विडम्बनं हि तत्।